ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहरिणे। ओम श्री गुरुभ्यो नमः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। पदवाक्य प्रमाण पारावारिणानां कैलासवासीनां विश्वनाथ स्वरूपाणां अस्मत् विद्यागुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य अस्माकं सर्वेषां पूज्यान् अध्यापनैकव्रतान् स्वामी चरणान् सश्रद्धं प्रणम्य अद्यतनं व्याख्यानं प्रारभ्यते। ह्यः वर्णात्कारः इत्यस्य निष्कृष्टं लक्षणं अस्माभिः प्रतिपादितमासीत्। तच्च लक्षणं वर्ण विशिष्टात् कार प्रत्ययः भवति। वैशिष्ट्यञ्च स्वाद्यवयवकत्व स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व स्वविशिष्टा घटितत्व एतत् तृतीय संबंधेन। तृतीय संबंध घटक वैशिष्ट्यञ्च स्वेतरत्व स्वसमभिव्याहृताकारेतरत्व इत्युभय संबंधेन। एकत्र समन्वयं प्रदर्शयामः। अत्र काठिन्यं नास्ति, केवलं सावधानतया श्रूयते एवञ्च लक्षणं कंठस्थीक्रियते चेत् काठिन्यं नास्ति किमपि। अतः नूतनैः छात्रैः न भेतव्यम्। तर्हि एकत्र समन्वयं प्रदर्शयामः। यथा हकारः अत्र सस्वर व्यञ्जनात् ह अ इत्यस्मात् कार प्रत्ययः चिकीर्षितः। नमस्ते महोदय, आदौ एकवारं शनैः शनैः लक्षणम् उच्यते चेत् लिखितुं प्रभवामि। हाँ हाँ, लिखन्तु लिखन्तु। वर्ण विशिष्टात् कार प्रत्ययः। वर्ण विशिष्टात् कार प्रत्ययः भवति। आम्, लिखितं वैशिष्ट्यञ्च स्वाद्यवयवकत्व स्वाद्यवयवकत्व आम्, स्ववृत्ति श्रावण प्रत्यक्ष आम्, स्ववृत्ति श्रावण प्रत्यक्ष
विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व स्वविशिष्टा घटितत्व एतत् तृतीय संबंधेन स्वविशिष्टा घटितत्व एतत् तृतीय संबंधेन तृतीय संबंध घटक वैशिष्ट्यंच तृतीय संबंध घटक वैशिष्ट्यंच स्वेतरत्व स्वसमभिव्याहृत अकारेतरत्व किम अकारेतरत्व स्वसमभिव्याहृत अकारेतरत्व संधि कृत्वा स्वसमभिव्याहृताकारेतरत्व इत्युभय संबंधेन। पुनः एकवारं वदामि आरम्भतः। वर्ण विशिष्टात् कार प्रत्ययो भवति। वैशिष्ट्यञ्च स्वाद्यवयवकत्व स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व स्वविशिष्टा घटितत्व एतत् तृतीय संबंधेन। तृतीय संबंध घटक वैशिष्ट्यञ्च स्वेतरत्व स्वसमभिव्याहृताकारेतरत्व इत्युभय संबंधेन। लिखितम्? आमाम्। अधुना लक्षण समन्वयात् पूर्वम् अवगच्छन्तु अस्य लक्षणस्य किमस्ति तात्पर्यम्। वर्ण विशिष्टः यः भविष्यति तस्मात् कार प्रत्ययः भविष्यति इति वार्तिकस्य अर्थः। एवञ्च सर्वत्रापि परिष्कारे स्वशब्देन विशिष्टात् पूर्वं यदा गच्छति तद्ग्राह्यम्। अत्र पश्यन्तु, सर्वत्रापि संबंधे स्व स्व इति वर्तते। स्वाद्यवयवकत्व, तर्हि अत्र स्वशब्देन किं ग्राह्यम्? पुनः स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व। अत्रापि स्वशब्दः वर्तते। पुनश्च स्वविशिष्टा घटितत्व, अत्रापि स्वशब्दः वर्तते।
तृतीय संबंध घटक वैशिष्ट्ये स्वेतरत्व अत्रापि स्वशब्दः वर्तते। पुनः स्वसमभिव्याहृत अकारेतरत्व अत्रापि स्वशब्दः वर्तते। तर्हि विशिष्टात् पूर्वं यदा गच्छति तदेव स्वशब्देन गृह्यते। तर्हि पश्यन्तु, वर्ण विशिष्टात् कार प्रत्ययो भवति। अत्र विशिष्टात् पूर्वं कस्य पदस्योपादानं वर्तते? उत्तम जी, वर्णपदस्य। हाँ, तर्हि सर्वत्रापि स्वशब्देन वर्णः ग्राह्यः। अवगतम्? आम्। विशिष्टात् पूर्वं यद् भवति तदेव परिष्कारे स्वशब्देन गृह्यते। अत्र वर्ण विशिष्टात् कार प्रत्ययो भवति इति वार्तिकार्थे विशिष्टात् पूर्वं वर्णस्य उपादानं वर्तते। अतः संबंध घटक स्वशब्देन वर्णस्य ग्रहणं कर्तव्यम्। अवगतम्? आम्। तर्हि समन्वयं कुर्मः। ह इत्यस्मात् कार प्रत्ययः विवक्षितः। ह इत्यस्मात् कार प्रत्ययः विवक्षितः। तर्हि ह इत्यत्र द्वौ वर्णौ स्तः, ह अ। तर्हि ह अ इति समुदायः कं वर्णं बोधयितुम् उच्चरितः? उत्तम जी। आम्। हवर्णम्। ह अ इति हवर्णं, ह वर्णं बोधयितुं ह अ इति समुदायः प्रवृत्तः। एवं खलु? आम्। हकार इत्यनेन हलपदबोध्यः ह वर्ण एव विवक्षितः। तर्हि वर्णबोधकत्वं ह अ इति समुदाये अस्ति न वा? अस्ति। अतः अस्मात् कार प्रत्ययः चिकीर्षितः। तदर्थं वर्णात् कारः इति वार्तिकस्य समन्वयः अत्र स्यात्। इदम् इष्टस्थलं वर्तते, अतः अत्र समन्वयः चिकीर्षितः। प्रथमः संबंधः वर्तते स्वाद्यवयवकत्व। तर्हि अत्र स्वशब्देन हकारः वर्णः ग्राह्यः। तर्हि स्वं हकारः, हकारः आद्यवयवः यस्य स स्वाद्यवयवकः। तर्हि हकाराद्यवयवकत्व ह अ इति समुदाये अस्ति न वा? अस्ति गुरुजी। तर्हि ह वर्णेन विशिष्टः ह अ इति समुदायः प्रथम संबंधेन जातः। ह वर्ण वैशिष्ट्यं ह अ इति समुदाये प्रथम संबंधेन आगतम्। अधुना द्वितीयं संबंधं पश्यामि। स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व। अयं ह अ इति समुदायः हत्वावच्छिन्न बोधजनकत्वेन उच्चरितः वर्तते न वा? अस्ति। यतोहि ह अ इति समुदायेन हत्वावच्छिन्नः हकार एव बोधव्यः वर्तते।
अतः हत्वावच्छिन्न विषयक बोध तात्पर्येण ह अ इति समुदायः उच्चरितः वर्तते। तर्हि अत्र द्वितीय संबंधस्य समन्वयं पश्यामः भवति न वा? तर्हि स्ववृत्ति स्वशब्देन यः प्रथम संबंधे स्वशब्देन वर्णः गृहीतः स एव वर्णः द्वितीय संबंध घटक स्वशब्देनापि ग्राह्यः। तर्हि अत्र द्वितीय संबंध घटक स्वशब्देन कः वर्णः ग्रहीष्यते? हकारः। तर्हि हकार वृत्ति श्रावण प्रत्यक्ष वर्णानां श्रावण प्रत्यक्षं जायते। प्रत्यक्षम् इत्युक्ते ज्ञानम्। तर्हि ज्ञानं विषये विषयता संबंधेन तिष्ठति, आत्मनि समवाय संबंधेन तिष्ठति इति भवन्तः जानन्ति। ज्ञानं विषये विषयता संबंधेन तिष्ठति, आत्मनि समवाय संबंधेन तिष्ठति। तर्हि श्रावण प्रत्यक्षम् इत्युक्ते ज्ञानं वर्ण विषयकं ज्ञानं वर्णे हकारे केन संबंधेन वर्तते? उत्तम जी, उत्तम जी, आम गुरुजी श्रूयते। केन संबंधेन? विषयता संबंधेन। विषयता संबंधेन। तर्हि हकार वृत्ति श्रावण प्रत्यक्ष विषयता हकारे वर्तते, विषयता वच्छेदक वच्छेदकं हकार वृत्ति धर्मः भवति। तर्हि हकार वृत्ति धर्मः कः अस्ति? हकारावच्छेदकम् न, हकार वृत्ति घट वृत्ति धर्मः कः अस्ति? हाँ, साधु हत्वम्। तर्हि हाँ, हत्वं वदतु हकारत्वं वा वदतु एकमेव। तर्हि स्ववृत्ति श्रावण प्रत्यक्ष विषयता वच्छेदक वर्णत्व व्याप्य जातिः हत्व जातिः तदवच्छिन्नः हकारः तदबोधनेच्छया तात्पर्य विषयत्वं ह अ इति समुदाये वर्तते। अतः स्ववृत्ति श्रावण प्रत्यक्ष विषयता वच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्वमपि ह अ इति समुदाये आगतम्। अतः ह अ इति समुदायः हकार विशिष्टः वर्ण विशिष्टः जातः। द्वितीय संबंधस्यापि समन्वयः जातः। तृतीयः संबंधः वर्तते स्वविशिष्टा घटितत्व। स्वविशिष्टः यः वर्णः भविष्यति तद अघटितत्व। अघटितत्वम् इत्यस्य अर्थः भवति अयुक्तत्वम्। तर्हि स्ववैशिष्ट्यं द्वाभ्यां संबंधाभ्याम् अत्र विवक्षितम्। प्रथमः संबंधः स्वेतरत्वम् एवञ्च स्वसमभिव्याहृत अकारेतरत्वम् इति उभाभ्यां संबंधाभ्यां तृतीय संबंध घटक स्ववैशिष्ट्यं विवक्षितम्। तर्हि अधुना पश्यन्तु। स्वं हकारः तद तद इतरत्वम्। इतरत्वम् इत्युक्ते भिन्नत्वम्। तर्हि हकारेतरत्वं घटे अस्ति न वा? अस्ति। अस्ति महोदय। अस्ति। द्वितीयः संबंधः वर्तते
स्वसमभिव्याहृत अकारेतरत्व। अत्र सर्वत्रापि स्वशब्देन ह इति वर्णः गृहीतः आसीत्। तर्हि स्वसमभिव्याहृत अकारः हकारोत्तरवर्ती अकारः तद इतरत्वं भिन्नत्वं घटे वर्तते न वा? आम वर्तते महोदय। तर्हि स्वेतरत्व स्वसमभिव्याहृत अकारेतरत्व इत्युभाभ्यां संबंधाभ्यां स्वविशिष्टः घटः जातः। तद अघटितत्वं ह अ इति समुदाये अस्ति न वा? अस्ति। यतोहि ह अ इति समुदायः घटेन युक्तः न वर्तते। यत्र यः युक्तः न भवति तत्र अयुक्तत्वम् अघटितत्वं भवति। तर्हि स्वविशिष्टः घटः तद अघटितत्वं ह अ इति समुदाये वर्तते। अतः तृतीय संबंधेनापि ह अ इति समुदायः हकार विशिष्टः जातः इति कृत्वा ह अ इत्यस्मात् सस्वर व्यञ्जनात् कार प्रत्ययः भवति। तर्हि हकारः ककारः हकारः इत्यादौ कार प्रत्ययः सिद्ध्यति। अधुना भवतां शंका स्यात् यत् सस्वर व्यञ्जन स्थले यत्र वर्ण समुदायात् कार प्रत्ययः चिकीर्षितः तत्र तु प्रथम संबंधः स्वाद्यवयवकत्व रूपः संबंधः घटते। किंतु यत्र एकस्मादेव वर्णात् कार प्रत्ययः चिकीर्षितः यथा अकारः इकारः उकारः ऋकारः इत्यादौ एकस्मादेव अचपद बोध्यात् वर्णात् कार प्रत्ययः चिकीर्षितः तत्र प्रथम संबंधस्य समन्वयः स्वाद्यवयवकत्व रूप प्रथम संबंधस्य समन्वयः कथं स्यात्? तर्हि उच्यते व्यपदेशिवद् भावेन स्वाद्यवयवकत्वं तत्र ग्राह्यम्। एकत्र समन्वयं पश्यामः। अ इत्यस्मात् कार प्रत्ययः चिकीर्षितः। तर्हि अवर्ण वैशिष्ट्यम् अ इत्यत्र वक्तव्यम्। प्रथम संबंधः वर्तते स्वाद्यवयवकत्वम्। तर्हि अत्र एक एव वर्णः अस्ति। अतः आद्यन्तवदेकस्मिन् यथा आभ्याम् इत्यादौ व्यपदेशिवद्भावेन अदन्ताङ्गत्वं गृह्यते तदवत् अत्रापि व्यपदेशिवद्भावेन एकस्मिन्नेव अकारे आद्यवयवकत्वं ग्राह्यम्। तर्हि व्यपदेशिवद्भावेन स्वाद्यवयवकत्वम् एकस्मिन् अ इत्यत्र वर्तते। अतः प्रथम संबंधेन अविशिष्टः अशब्दः जातः। द्वितीयः संबंधः वर्तते स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व। अत्र स्वम् अकारः अ तदवृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जातिः अत्व जातिः तदवच्छिन्नः अ तद्बोधनेच्छया तात्पर्य विषयत्वमपि अशब्दे वर्तते इति कृत्वा द्वितीयः संबन्धः अपि गतः। तृतीयः संबन्धः अस्ति स्वविशिष्टाघटितत्व। वै अत्र पूर्वोक्तरीत्या वैशिष्ट्यं स्वेतरत्व स्वसमभिव्याहृत अकारेतरत्व। तर्हि अत्र स्वम् अकारः तद इतरत्वं घटे वर्तते। अत्रापि घट एव ग्राह्यः। पटोपि ग्रहीतुं शक्यते मठः अपि ग्रहीतुं शक्यते। उदाहरणार्थं घटः गृह्यते।
तर्हि स्वेतरत्वं घटे वर्तते। एवं च स्वसमभिव्याहृत स्वम् अकारः स्वसमभिव्याहृत अत्र अकारः नास्ति, अतः तदितरत्वं सुतरां घटे संघटते। एवं च स्वेतरत्व स्वसमभिव्याहृत अकारे तत्व इत्युभय संबंधेन स्वविशिष्टः घटः तद अघटितत्वम् अकारे अशब्दे वर्तते, अतः अवर्ण विशिष्टः अशब्दः जातः, तस्मात् कारप्रत्ययः भविष्यति। इदानीं तच्छब्दात् कारप्रत्ययस्य आपत्तिः नास्ति, यतोहि अत्र द्वौ सम्बन्धौ स्तः। प्रथमसम्बन्धः द्वितीयः सम्बन्धश्च अस्ति, किन्तु तृतीयः सम्बन्धः न वर्तते। प्रथमसम्बन्धः कथमस्ति? स्वाद्यवकत्वं स्वं तकारः तदाद्यवकत्वं तच्छब्दे वर्तते इति कृत्वा प्रथमसम्बन्धः अस्ति। द्वितीयः सम्बन्धः स्ववृत्तिश्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्वं स्वं तकारः तद्वृत्तिश्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जातिः तत्त्वं तदवच्छिन्नः तकारः तदबोधनेच्छया तात्पर्य विषयत्वं तच्छब्दे वर्तते, किन्तु स्वविशिष्टा घटकत्वरूपः सम्बन्धः नास्ति। कथम्? अधुना पश्यन्तु। स्वेतरत्वं स्वपदेन तकारः गृहीतः, स्वेतरत्वं तत् शब्दघटक दकारे अस्ति, तकार भिन्नत्वं दकारे वर्तते, अतः प्रथमसम्बन्धेन तकार विशिष्टः दकारः स्वसमभिव्याहृत अकारेतरत्वमपि अस्ति। स्वं तकारः तत्समभिव्याहृत अकारः तच्छब्दघटक तकारोत्तरवर्ती अकारः तदितरत्वमपि तच्छब्दघटक दकारे अस्ति। एवं च स्वेतरत्व स्वसमभिव्याहृत अकारेतरत्व इत्युभय सम्बन्धेन तकार विशिष्टः दकारः जातः, तद् घटितत्वमेव तच्छब्दे वर्तते, अघटितत्वं नास्ति इति कृत्वा तृतीय संबंधस्य अभावात् तवर्ण विशिष्टः तच्छब्दः न जातः, अतः तस्मात् कारप्रत्ययः न भविष्यति। अधुना तच्छब्दात् कारप्रत्ययस्य आपत्तिः न वर्तते। कथं? तत्र आद्यौ द्वौ संबंधौ संघटेते, किंतु तृतीयः संबंधः न संघटते। कथं? तर्हि पश्यन्तु, तच्छब्दे वर्णाद्यवयवकत्वमपि अस्ति। स्वशब्देन तकारः गृहीतः, तदाद्यवयवकत्वं तच्छब्दे वर्तते इति कृत्वा प्रथम संबंधः गतः। द्वितीयः संबंधः अपि गच्छति, यतोहि स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्वं तच्छब्दे वर्तते, यतोहि तच्छब्द तकारं बोधयतु इत्याकारकं वक्तुस्तात्पर्यं भवितुमर्हति। अतः स्वं तकारः तद्वृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जातिः तत्त्वजातिः तदवच्छिन्नः तकारः तदबोधकत्वेन तात्पर्य विषयत्वं तच्छब्दे वर्तते इति कृत्वा द्वितीयः संबंधः गच्छति। तृतीयः परं तृतीयः संबंधः न गच्छति, यतोहि तृतीयः संबंधः वर्तते स्वविशिष्टा घटितत्व। तथा हि अत्र स्वं तकारः त वर्णः तद् विशिष्टः भवति दकारः। वैशिष्ट्य नियामकः संबंधः स्वेतरत्वं, तर्हि स्वं त तदितरत्वं तच्छब्द घटक दकारे वर्तते, अतः स्वेतरत्व संबंधेन तत् तकार विशिष्टः दकारः। द्वितीयः संबंधः अस्ति स्वसमभिव्याहृत अकारेतरत्व, स्वं त
तत्समभिव्याहृत अकारः तच्छब्द घटक तकारोत्तरवर्ती अकारः तदितरत्वमपि दकारे वर्तते। अतः स्वेतरत्व स्वसमभिव्याहृत अकारेतरत्व इत्युभाभ्यां संबंधाभ्यां तवर्ण विशिष्टः दकारः जातः। तद् घटितत्वमेव वर्तते तच्छब्दे अघटितत्व नास्ति। अतः तच्छब्दात् कार प्रत्ययस्य आपत्तिः न वर्तते तृतीय संबंधस्य अभावात्। एवञ्च तच्छब्दादपि दोषः वारितः, सस्वर व्यञ्जनादपि कार प्रत्ययः साधितः, अच पदबोध्यात् अकारादिभ्यः अपि कार प्रत्ययः साधितः, अतः न दोषः। इदानीं भवतां प्रश्नः स्यात् यत् तच्छब्दात् कार प्रत्ययः न भवति तर्हि अलङ्कारः अलम् शब्दात् कथं कार प्रत्ययः, एवकारः एव शब्दात् कथं कार प्रत्ययः। तर्हि उच्यते एवकार इत्यादौ क्री धातोः घय प्रत्ययेन पूर्वं कार शब्दः निष्पाद्यः। एवञ्च एवस्य कारः एवकारः इति षष्ठी समासेन एवकार शब्दः साधनीयः। एवमेव अलङ्कार अयमपि शब्दः षष्ठी समासेन साधनीयः। अथवा वर्णात्कारः इति वार्तिके रोगाख्यायां रबुल बहुलम इत्यस्मात् सूत्रात् बहुलम इत्यनुवर्तते। अतः बाहुलकात् कार प्रत्ययः अलङ्कारः एवकारः इवकारः इत्यादौ ओंकारः इत्यादौ बाहुलकात् कार प्रत्ययः साधनीयः। एवं रीत्या भवद्भिः वर्णात्कारः इत्यस्य परिष्कृतः अर्थः अवगतः। इदानीं शेखरकारैः महोदय एकत्र पृच्छामि। पृच्छन्तु। तृतीय संबंधस्य द्वितीयं वैशिष्ट्यम् अस्ति स्वसमभिव्याहृत अकारेतरत्वं। तर्हि यदा ह्रस्व इकारे समन्वयः तदानीं स्वम् इकारः तत् समभिव्याहृत तत् व्याहृतत्वम् अत्र अकारः नास्ति। तर्हि तत् समभिव्याहृत अकारेतरत्वं घटे इति वक्तुं शक्यते। यदि लक्षणस्य एकदेशः एव न प्रवर्तते अत्र तत् समभिव्याहृत अकारः नास्ति तर्हि तत् समभिव्याहृत अकारेतरत्वं घटे इति कथं वक्तुं शक्यते? वदामि। अधुना भवताम् एवं प्रश्नाशयः यत् स्वसमभिव्याहृत अकारेतरत्वम् इत्यस्य आशयः स्वसमभिव्याहृत अकार प्रतियोगिक भेदवत्वम्। तर्हि स्वसमभिव्याहृत अकार प्रतियोगिक भेदस्य प्रतियोगी भवति स्वसमभिव्याहृत अकारः। एवञ्च यदि स्वसमभिव्याहृत अकार एव नास्ति अप्रसिद्धः तर्हि अप्रसिद्ध प्रतियोगिक भेदः घटे कथं वक्तुं शक्यते? अयमेव भवताम् आशयः खलु? आम्। उत्तम महोदय, अयमेव आशयः खलु? आम् महोदय, अयमेव आशयः। तस्य समाधानम् उच्यते यत् अकार प्रतियो इकार समभिव्याहृत अकारः न अप्रसिद्धः। इकार समभिव्याहृत अकारः प्रसिद्धः वर्तते। कुत्र प्रसिद्धः? गच्छति अत्र। अत्र पश्यन्तु, गच्छति इत्यत्र इकार समभिव्याहृत अत्र घटक अकारः अस्ति न वा? अस्ति। अस्ति। अतः इकार समभिव्याहृत अकारः प्रसिद्धः न वा? आम्, प्रसिद्धः।
तत्प्रतियोगिक भेदः घटे वक्तुं शक्यते न वा? आम् शक्यते। अतः अत्र अ इ उण इत्यत्र इकार समभिव्याहृत अकारः नास्ति सत्यं, किन्तु कुत्रापि इकार समभिव्याहृत अकारः नोपलभ्यते इदं तु वक्तुं न शक्यते। इकार समभिव्याहृत अकारः अन्यत्र प्रसिद्धः, अन्यत्र प्रसिद्धस्य इकार समभिव्याहृत अकारस्य भेदः घटे उच्यते। अतः अयं भेदः प्रसिद्ध प्रतियोगिकः भवति। इदानीं भवतां तत्र प्रश्नः स्यात् यत् आचार्यः अ इ उण इत्यत्र अकारः भिन्नः, गच्छति अत्र इत्यत्र यः इकारः वर्तते स भिन्नः, तर्हि अत्र अ इ उण सूत्रघटक इकारादेव कार प्रत्ययः विवक्षितः, गच्छति शब्द घटक तकारोत्तरवर्ती इकारात् तु कार प्रत्ययः न विवक्षितः। तर्हि इकार प्रतियोगिक इकार समभिव्याहृत अकारः तत्र प्रसिद्धः अस्तु, किन्तु यस्मात् कार प्रत्ययः चिकीर्षितः तस्मात् तत्र इकार समभिव्याहृत अकारः नास्त्येव। अतः अप्रसिद्ध प्रतियोगिकत्वम् अस्य भेदस्य स्यादेव। तर्हि उच्यते सत्यं व्यक्ति पक्षे इदं वक्तुं शक्यते, किन्तु जाति पक्षे तु वर्ण समाम्नायस्थ इकार एव सर्वान् इत्वावच्छिन्नान् बोधयति। अतः जाति पक्षे अ इ उण सूत्र घटक इकार भेदः गच्छति इत्यत्र इकारे नास्ति। तर्हि उच्यते जाति पक्षे अस्तु भेदः न स्यात्, व्यक्ति पक्षे भेदस्तु अस्त्येव। तर्हि उच्यते प्रत्याहारेषु भगवता भाष्यकृता जाति पक्ष एव आश्रितः। अवात्ताम् इत्यत्र दोषवारणाय सर्वत्र प्रत्याहार ग्रहणेषु जाति पक्ष एव भगवता भाष्यकृता अनुमोदितः वर्तते, स्वीकृतः वर्तते। अतः वर्ण विषयेपि जाति पक्ष एव अंगीकार्यः। अयं विचारः अग्रे शेखरकृद्भिः स्वयमेव प्रदर्शयिष्यते यत् जाति पक्षे प्रत्याहार विषये जाति पक्ष एव अंगीकृतो वर्तते। इको यणचीति शब्दरत्न ग्रन्थे च हरिदीक्षितैः जाति पक्षस्यैव समर्थनं प्रत्याहार विषये स्वीकृतम्। अवगतम्? आम् महोदय, सम्यक्तया अवगतं महोदय। अतः इदानीं शेखरकृद्भिः अ इ उण इत्यत्र सन्धिकार्यं कुतो न भवति इति प्रश्नस्य समाधानाय अन्यैः आचार्यैः यदुत्तरं दत्तं तेषु उत्तरेषु प्रधानम् उत्तरं भवति सिद्धान्तकौमुद्याः टीकाकारस्य सिद्धान्तरत्नाकरकारस्य मतं। तन्मतं खण्डयितुं पूर्वं तस्य मतस्य अनुवादं करोति शेखरकारः। तत्र अ इ उण इत्यादौ सन्धिकार्यं कुतो न जातम् इति प्रश्ने सिद्धान्तरत्नाकरकारः वदति उपजीव्य विरोधात् न सन्धिकार्यम्। इदं समाधानं कैयटमताभिप्रायेण सिद्धान्तरत्नाकरकारैः उक्तम्। उपजीव्य विरोधात् न सन्धिकार्यम् एतादृशं वाक्यं साक्षात् प्रदीप ग्रन्थे नोपलभ्यते, किन्तु प्रदीप ग्रन्थस्य तात्पर्यं
अत्रैव वर्तते उपजीव्य विरोधात् न संधि कार्यम् तत्तात्पर्यं गृहीत्वैव सिद्धांत कौमुद्याः टीकाकारैः सिद्धांत रत्नाकरकारैः उपजीव्य विरोधात् न संधि कार्यम् इत्युक्तम्। अधुना उपजीव्य विरोधः कथं भवति तर्हि शेखर कृद्धिः उच्यते अजादि संज्ञा ग्रह काले आद्गुणः इत्यादीनाम् अनिष्पत्त्या तदप्रवृत्तौ अविकृत रूपाकारादिषु गृहीताजादि पद शक्तिः पश्चात् अच प्रत्याहारे ज्ञाते उपेन्द्र इत्यत्रापि तत्प्रवृत्तौ विरुध्येत नहि संधि कार्ये कृते अविकृत रूप श्रवणं भवतीति तस्मात् उपजीव्य विरोधात् न संधि कार्यम् इति योजनीयम्। अस्य कः आशयः तर्हि उच्यते यदा आदिरन्तेन सहेता इति सूत्रेण अजादि संज्ञा क्रियते वर्ण समाम्नाये अजादि पदस्य शक्ति ग्रहः कार्यते तदानीम् आद्गुणः इति सूत्रस्य निष्पत्तिः स्थितिः न वर्तते। कथं तर्हि प्रत्याहार निर्माणानन्तरमेव प्रत्याहार घटित सूत्राणां निष्पत्तिः कर्तुं शक्यते। प्रत्याहार निर्माणात् पूर्वं प्रत्याहार घटितानाम् इको यणचि आद्गुणः वृद्धिरेचि इत्यादि सूत्राणां निर्माणं कर्तुं न शक्यते। कथं न शक्यते तर्हि उच्यते यावत् पर्यन्तं प्रत्याहाराणां निर्माणं न जातं तावत् पर्यन्तं प्रत्याहार घटित विधिशास्त्राणां शाब्दबोध एव न भविष्यति। यथा अधुना एवं मन्यताम् अच प्रत्याहारस्य निर्माणं न जातं तर्हि इको यणचि इति सूत्रजन्य शाब्दबोध एव न भवितुमर्हति। कथं न भवितुमर्हति तर्हि भवन्तः जानन्ति शाब्दबोधं प्रति वाक्य घटक पदजन्य पदार्थोपस्थितिः कारणं भवति। तर्हि अधुना वाक्यं भवति इको यणचि इत्येतत् वाक्यजन्य शाब्दबोधं प्रति वाक्य घटक पदजन्य पदार्थोपस्थितेः कारणतया इक पदजन्य पदार्थोपस्थितिः यण पदजन्य पदार्थोपस्थितिः अच पदजन्य पदार्थोपस्थितिश्च न वर्तते। अतः इको यणचि इत्येतत् सूत्रजन्य शाब्दबोध एव न स्यात्। अतः उच्यते प्रत्याहार निर्माणात् पूर्वं प्रत्याहार घटित शास्त्राणां शाब्दबोधानुदयात् तेषां निष्पत्तिरेव नास्ति स्थिति एव नास्ति। यतो हि आचार्यैः प्रामाणिकैः आचार्यैः शाब्दबोधाजनक वाक्य प्रयोगः नैव क्रियते। अतः प्रत्याहार निर्माणात् प्राक् आद्गुणः इत्यादि शास्त्राणां स्थितिरेव नास्ति अनिष्पत्तिरेव नास्ति। एवञ्च आद्गुण इति शास्त्रस्य निष्पत्त्यभावात् अ इ उण इत्यादौ अजादि संज्ञा ग्रह काले आद्गुण इति शास्त्रस्य प्रवृत्तिः न भवति। प्रवृत्त्यभावे अच पदस्य अविकृत अकारादिषु रूपेषु शक्तिग्रहः भवति। तदानीम् आद्गुण इत्यस्य अ इ उण इत्यत्र प्रवृत्त्यभावात् अतः अविकृत रूपादिषु अच पदस्य शक्तिग्रहः जातः।
शक्तिग्रहे जाते आद्गुणः इति शास्त्रस्य निष्पत्तिरपि जाता। निष्पत्तौ सत्याम् अचपदजन्य पदार्थोपस्थितेः सत्वात् आद्गुणः इत्येतत् सूत्रजन्य वाक्यार्थबोधः जातः। वाक्यार्थबोधानन्तरम् उपेन्द्रः इत्यत्र यथा आद्गुणः इति शास्त्रं प्रवर्तते तद्वदेव यदि अ इ उण इत्यादावपि आद्गुणः इति शास्त्रस्य प्रवृत्तिः स्यात् तदा उपजीव्य विरोधः स्यात्। यतोहि यत् अविकृतम् अकारादिकं गृहीत्वा अच पदस्य शक्तिग्रहः जातः तदेव अच पदम् आद्गुणः इति सूत्रस्य कृते स्वार्थं समर्प्य शाब्दबोधं प्रति कारणं भूत्वा अ इ उण इत्यादौ विकृत रूप श्रवणे निमित्तं भवितुं नार्हति। सन्निपात विधिर निमित्तं तद्विघातस्य। वदन्तु। आमां तदेव कथयामि। न श्रुतं, वदन्तु। सन्निपातलक्षणविधिविषये सन्निपातलक्षण सन्निपातलक्षणविधिरनिमित्तं तद्विघातस्य इत्यनया परिभाषया। अतः अविकृत अकारादिषु रूपेषु अजादिपदानाम् आदिरन्तेन सहेता इति सूत्रेण शक्तिग्राहितत्वात् आद्गुणः इति शास्त्रस्य अ इ उण इत्यादौ संध्यर्थं प्रवृत्तिः न भवति उपजीव्य विरोधात् इति सिद्धान्तरत्नाकरकारस्य मतम्। तन्मतं नागेश भट्टाय न रोचते, अतः तन्न इत्यादिना खंडनं क्रियते नागेश भट्टैः। तथा हि एकवारं पंक्तिं पठामि। यत्तु उपजीव्य विरोधात् संधिर्न तथा हि अजादि संज्ञा ग्रह काले आद्गुण इत्यादीनाम् अनिष्पत्त्या तदप्रवृत्तौ इत्युक्ते आद्गुण इति शास्त्राप्रवृत्तौ अविकृत रूपाकारादिषु गृहीताजादिपद शक्तिः पश्चात् अच प्रत्याहारे ज्ञाते उपेन्द्र इत्यत्रापि तत्प्रवृत्तौ विरुध्येत। न हि संधि कार्ये कृते अविकृत रूप श्रवणं भवतीति। तन्न शेखरकारैः उच्यते सिद्धांत रत्नाकरकारस्य मतं समीचीनं न वर्तते। कथं न समीचीनम् अस्ति तर्हि शेखरकाराणाम् आशयः वर्तते यत् शक्तिग्रहे अविकृतत्वम् उपजीव्यं न भवति, कारणं न भवति। अजादिपदानां शक्तिग्रहे अविकृतत्वम् अर्थात अविकृत रूपत्वम्, अकारादीनां अविकृत रूपत्वम् कारणं न भवति, उपजीव्यं न भवति। कथं? तर्हि भवन्तः जानन्ति आदिरन्तेन सहेता इति सूत्रेण अच पदस्य कुत्र शक्तिग्रहः प्रथमतया कार्यते? अकारादि चान्त समुदाये। इक पदस्य इकारादि कान्त समुदाये शक्तिग्रहः कार्यते। इकारादि कान्त समुदायस्य क्वचिदपि लक्ष्ये अभावात् समुदायेषु अवतरन्ति संज्ञा प्रत्येकम् अवयवेषु विश्राम्यति इति सिद्धान्तः। तर्हि आदिरन्तेन सहेता इति सूत्रेण
अच पदस्य अकारादि चान्त समुदाये शक्तिग्रहः कार्यते। तर्हि संधि कार्ये कृतेपि अकारादि चान्त समुदायत्वं तु तत्र अस्त्येव। तस्य समुदायस्य व्यघातः संधि कार्ये कृते न भवति। किंच एकवारं यदि अच पदस्य शक्तिग्रहः जातः तर्हि पुनः अर्थान्तरे अच पदस्य शक्तिग्रहस्य आवश्यकता न भवति। अतः शक्तिग्रहार्थम अविकृत रूपत्वस्य कारणत्वं न वर्तते। अतः संधि कार्ये कृतेपि उपजीव्य विरोधः न भवति। एतदभिप्रायेन शेखरकारैः तन्न पुनः अच पदस्य अर्थान् इदं किं सम्यक् अस्ति, यतोहि तत्र उपजीव्यं तु अविकृत आकार एव भवति। अन्यथा इकारविषये यदि पश्यामः, इकारस्य स्थाने यदा यण् भविष्यति तर्हि अ इ इत्यत्र इकारस्य स्थाने यत् यकारः भविष्यति सन्धौ, तदानीं तु इ प्रत्याहारः न भविष्यति। अतः तत्र प्रत्याहारार्थम् उपजीव्य अविकृत इकार एव अपेक्षते। इकारश्चेत् तु इक् प्रत्याहारः न सेत्स्यति। न, अधुना पश्यन्तु, अच पदस्य कुत्र शक्तिग्रहः? इकारादि चान्त समुदाये। इक् पदस्य इच् पदस्य वा कुत्र शक्तिग्रहः? एकं पश्यामः। अच पदस्य कुत्र शक्तिग्रहः? आदिरन्तेन अकारादि चान्त समुदाये। अकारादि चान्त समुदाये। तर्हि शक्तिग्रहार्थम उपजीव्यं भवति अकारादि चान्त समुदायः। एवं खलु? तस्याम् अवस्थायां तु अविकृत रूप श्रवणमेव अस्ति। यदा शक्तिग्रहः भवति तदा सत्यम्। अकारादि चान्त समुदाये यदा शक्तिग्रहः भवति तदा तु अविकृत श्रवणे एव शक्तिग्रहः भवति। सत्यं सत्यं सत्यं। किन्तु कारण शक्तिग्रहार्थं या सामग्री अपेक्षिता, अत्र कीदृशी सामग्री अपेक्षिता? अकारादि चान्त समुदाय रूपा सामग्री अपेक्षिता। तस्यां सामग्र्याम् अविकृत अकारादि रूपत्वस्य समावेशः अस्ति। यदि एवं एवं पश्यन्तु, आदिरन्तेन सहेता यदि सूत्रम् अविकृत अकारादि चान्त समुदाये अच पदस्य शक्तिग्रहं बोधयेत्, तदा अविकृत रूपत्वमपि कारणकुक्षौ प्रविष्टं स्यात्। किन्तु तथा अविकृत अकारादि चान्त समुदाये शक्तिग्रहः अच पदस्य इति तु आदिरन्तेन सहेता इति सूत्रेण न बोध्यते। आदिरन्तेन सहेता इति सूत्रेण अच पदस्य कुत्र शक्तिग्रहः बोध्यते? शुद्धे अकारादि चान्त समुदाये। शुद्धे इत्युक्ते अविकृत रूप विशिष्टा भाववती अकारादि चान्त समुदाये एव शक्तिग्रहः बोध्यते। तर्हि शक्तिग्रहार्थं कीदृशी सामग्री अपेक्षिता? अविकृत अकारादि चान्त समुदाय रूपा सामग्री अथवा केवलं चान्त अकारादि चान्त समुदाय रूपा सामग्री? अकारादि चान्त समुदाय रूप सामग्री मात्रम् अपेक्षते। तर्हि तस्य यतोहि आदिरन्तेन सहेता इति सूत्र घटक पदैः तादृश एव अर्थः लभ्यते। अकारादि अन्ते नेता सहित आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अर्थात् अन्ते नेता सहित उच्चार्यमाणः आदिः आद्यन्ताक्षिप्त समुदायस्य
समुदाय घटकस्य स्वस्य च बोधकः भवति। अयमेव अर्थः लभ्यते खलु। नाम तत्र विकृत आद्यन्ताक्षिप्त अविकृत किमपि समुदाय नास्ति। नास्ति तदेव। तर्हि कारणकुक्षौ विकृतत्वस्य अविकृतत्वस्य वा प्रवेशः न वर्तते। एवं स्पष्टम्। उपजीव्यम् इत्युक्ते कारणं। यदि कारणकुक्षौ विकृतत्वस्य अविकृतत्वस्य च यदि प्रवेशः स्यात् तदा उपजीव्य विरोधः वक्तुं शक्यते। किन्तु अधुना पश्यन्तु कुत्र उपजीव्य विरोधः कुत्र अस्ति। तर्हि एकत्र अहं प्रदर्शयामि। यथा नामी इति वर्तते सूत्रम्। अजन्ताङ्गस्य दीर्घः स्यात् नामी। तत्र अत्र नामी इति सूत्रेण दीर्घे कर्तव्ये उपजीव्य विरोधः अस्ति। कथं? राम आम इति स्थिते षष्ठी बहुवचने हरस्व नद्यापो नुट् इति सूत्रं वर्तते। हरस्वान्तात् आवन्तात् नद्यन्तात् परस्य आमः नुडागमः स्यात् इति सूत्रस्य अर्थः। तर्हि हरस्व नद्यापो नुट् इति सूत्रेण नुडागम विधानार्थं ह्रस्वान्ताङ्गाव्यवहित परत्वं कारणकुक्षौ प्रविष्टं न वा। यतोहि सामान्यस्य आमः नुडागमः न विधीयते अपितु ह्रस्वान्त अंग अव्यवहित उत्तरत्व विशिष्टस्यैव आमः नुडागमः विधीयते। तर्हि नुडागम रूप कार्यं प्रति ह्रस्वान्ताङ्गाव्यवहितोत्तरत्व विशिष्टस्य कारणकुक्षौ प्रवेशः अस्ति न वा? अस्ति। यदि नामी इति सूत्रेण दीर्घः क्रियते तर्हि यादृशं ह्रस्वान्ताङ्गाव्यवहितोत्तरत्व विशिष्ट रूपं कारणं निमित्तीकृत्य अयं नुडागमः जातः। स नुडागमः नामी इति सूत्रस्य कृते नामी इति सूत्रेण विधीयमान दीर्घं प्रति कारणीभूत्वा स्व उपजीव्यस्य ह्रस्वान्ताङ्गाव्यवहितोत्तरत्व विशिष्ट रूपस्य कारणस्य विघातकः भवितुं नार्हति। उपजीव्य विरोधात् तत्र वक्तुं शक्यते उपजीव्य विरोधः अस्ति। किन्तु अत्र आदिरन्तेन सहेता इति सूत्रं तु केवलम् अकारादि चान्त समुदाये एव अजादिपदस्य शक्तिग्रहः कार्यते। तर्हि शक्तिग्रहार्थम् अकारादि चान्त समुदाय एव कारणतया अपेक्षितः। कारणकुक्षौ अविकृतत्वस्य विकृतत्वस्य वा प्रवेशः न वर्तते। यदि प्रवेशः नास्ति तर्हि विकृत रूपे जातेपि उपजीव्यस्य कारणस्य विरोधः न भवति। अवगतम्? आमां महोदय। अधुना उत्तम महोदयैः पृष्टं यत् आचार्याः यदि सन्धिकार्यं भवति तर्हि इक प्रत्याहार एव न भविष्यति। यतोहि सन्धिकार्ये कृते इकारस्य स्थाने विकृतः वर्णः भविष्यति। तर्हि इक प्रत्याहार एव न भविष्यति। अधुना पश्यन्तु इक प्रत्याहारः एचो यवायावः आद्गुणः इति शास्त्रस्य प्रवृत्तेः प्रागेव इक प्रत्याहारः जातः। एच प्रत्याहारः जातः। अधुना पश्यन्तु यदि सन्धि कार्यं स्यात् तर्हि अ इ इत्यत्र सन्धि कार्ये कृते ए इति स्यात्। तदनन्तरम् उकार योगः वर्तते तर्हि एचो यवायावः इति सूत्रेण अयादेशे अ य उ ण इति रूपं स्यात्। किन्तु इदं रूपं स्यात् सत्यं, किन्तु एतादृश रूप सत्वदशायाम् इक् प्रत्याहारः न निर्मातव्यः वर्तते। यतोहि एचो यवायावः
इको यणचि आद्गुणः इत्यादीनां प्रत्याहार घटितानां सूत्राणां प्रवृत्तेः प्राक् अनिष्पत्तेरेव प्राक् एच प्रत्याहारः इक प्रत्याहारः अच प्रत्याहारः निष्पन्नः वर्तते। पुनः अच पदस्य इक पदस्य अर्थान्तरे शक्तिग्रहस्य आवश्यकता न वर्तते। एच प्रत्याहारः निष्पन्नः अतएव तु एचो यवायावः इति सूत्रस्य प्रवृत्तिः जाता। यदि एच प्रत्याहारः एव न निष्पन्नः स्यात् तर्हि एचो यवायावः इति सूत्रस्य प्रवृत्तिः कथं स्यात्। अतः एचो यवायावः इति सूत्रस्य प्रवृत्तेः प्रागेव एच प्रत्याहारः इको यणचि इति सूत्रस्य प्रवृत्तेः प्रागेव इक प्रत्याहारः आद्गुणः इति सूत्रस्य प्रवृत्तेः प्रागेव अच प्रत्याहारः निष्पन्नः वर्तते। तस्य शक्तिग्रहः तत्तत् प्रत्याहारस्य शक्तिग्रहः जातः अस्ति। अतः पुनः शक्तिग्रहस्य आवश्यकता न वर्तते। अतएव शेखरकारैः उच्यते पुनः अच पदस्य अर्थान्तरे शक्त्यग्रहेण तद विरोधाभावात्। यदि पुनः अर्थान्तरे शक्तिग्रहस्य आवश्यकता स्यात् तदा भवदुक्तः प्रश्नः वक्तुं शक्यते। किन्तु सकृत् अजादिपदानां शक्तिग्रहः जातः तर्हि तेन जातशक्तिग्रहेणैव सर्वत्र व्याकरणशास्त्रे व्यवहार संभवे अर्थान्तरे अजादिपदानां शक्तिग्रहस्य आवश्यकता न भवति। अवगतम्? आम् आं महोदय। तर्हि पुनः अच पदस्य अर्थान्तरे शक्त्यग्रहेण तद्विरोधात्। तर्हि इदानीं सन्देहः स्यात् अस्तु सिद्धान्तरत्नाकरकाराणां मते उपजीव्य विरोधः नास्ति किन्तु संधिकार्ये कृते सन्देहस्तु स्यादेव। अच प्रत्याहारे के वर्णाः आयान्ति संधिकार्ये कृते सन्देहः स्यात्। कश्चन छात्रः एवं अवगन्तुं शक्नुयात् यत् अच प्रत्याहारे यकारः अपि आगच्छति यतो हि इको अ इ उण् इत्यत्र संधिकार्ये कृते अ य उ ण इति रूपं स्यात्। तर्हि अत्र अच प्रत्याहारे अक प्रत्याहारे यकारस्यापि प्रवेशः अस्ति इति सन्देहस्तु स्यादेव। तर्हि उच्यते सन्देहः भवितुमर्हति किन्तु व्याख्यानतो विशेष प्रतिपत्तिर्नहि सन्देहादलक्षणम् इत्यनया परिभाषया सन्देहस्य निवृत्तिः कर्तुं शक्यते। न च सन्धौ सन्देहः व्याख्यानतो निर्णय संभवात् इति कृत्वा शेखरकारैः सिद्धान्तरत्नाकरकाराणां मतं खण्डितम्। अत्रैव स्थापयामि। भवताम् अधिकः कालः मया नीतः। नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकं मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम्। श्रीगुरुभ्यो नमः। यदि केषाञ्चन प्रश्नाः वर्तन्ते चेत् कृपया वदन्तु। महोदय तत्र एकः लघुप्रश्नः अस्ति। अच् प्रत्याहारार्थम् उक्तम् अकारादि चान्त समुदाय एव उपजीव्यम् अस्ति। तद् विकृतं वा अविकृतं वा शुद्धं वा इति किमपि तत् कारणकुक्षौ न प्रविष्टं। केवलम् अच् प्रत्याहारार्थम् अकारादि चान्त समुदाय एव उपजीव्यम्। परन्तु तथापि सामर्थ्यात् तु इदम् अवगम्यते यत् अकारादि चान्त समुदायः यः भविष्यति सः अविकृतः भविष्यति, अन्यथा तु प्रत्याहारः न भविष्यति। अतः सामर्थ्यात् तु इदम् अवगम्यते यत् अविकृतमेव तत् स्यात्। तर्हि तत् अविकृतं यद्यपि कारणकुक्षौ प्रविष्टं नास्ति तथापि सामर्थ्यात् अविकृतं भविष्यति इति ज्ञायते। अतः अविकृतमपि तत्र कारणत्वेन ग्रहीतुं न शक्यते। न अधुना सूत्रेण यादृशः अर्थः लब्धः तत्र आक्षेपात् तात्पर्यवशात् अविकृत रूपस्य प्रवेशः अस्तु किन्तु अविकृतत्वम् आदिरन्तेन सहेता इति सूत्रे केनचित् पदेन बोधितं न वर्तते। तत्तु सत्यम्। शृण्वन्तु। पदाबोधितस्य
पदेन अबोधितस्य अर्थस्य शाब्दत्वं शाब्दबोध विषयत्वं नैवाङ्गीक्रियते। व्युत्पत्तिवादे भवद्भिः पठितं स्यात् खलु। पदेन अनुपस्थितस्य अर्थस्य आक्षेपेण अर्थापत्या वा लब्धस्य अर्थस्य शाब्दबोध विषयत्वं नैवाङ्गीक्रियते। तर्हि अर्थात् अस्माभिः ज्ञायते यत् अभिकृतेषु अकारादि रूपेषु एव अजादिपदानां शक्तिग्रहः भवति। यतोहि शक्तिग्रह काले अजादिपद घटितानां विधिशास्त्राणां निष्पत्तिरेव नास्ति। अतः निष्पत्त्यभावात् संधि कार्यं न जातं। तर्हि पारिशेषात् अविकृत अकारादिषु रूपेषु एव शक्तिग्रहः भविष्यति। एतत्तु सत्यं, किन्तु अविकृतत्वम् आदिरन्तेन सहेता इति सूत्र घटकेन केनचित् पदेन उपस्थाप्यमानं न वर्तते। अतः आदिरन्तेन सहेता इति सूत्रजन्य शाब्दबोधे तस्य विषयत्वं न भवति। विषयत्वाभावे कारणकुक्षौ प्रवेशः नास्ति। अस्तु महोदय। अवगतम्? पदेन उपस्थितस्यैव कारणत्वेन अन्वयः, अधुना अन्वयः नास्ति तथा। अधुना एकम् अहम् उदाहरणं वदामि। अधुना राहुलः मुखेन वदति इति वाक्यं वर्तते। राहुलः मुखेन वदति इति वाक्यमस्ति। अधुना पश्यन्तु, अत्र वाक्ये कति पदानि सन्ति? राहुलः मुखेन वदति इति त्रीणि पदानि सन्ति खलु। आम्। अत्र स्वमुखेन वदति परमुखेन वा वदति इति भवतां सन्देहः भवति? न भवति। न भवति। किन्तु स्वमुखस्य उपस्थापकं किञ्चित् पदमत्र श्रूयते। केवलं मुखोपस्थापकं पदं तु श्रूयते मुखेन वदति, किन्तु स्वमुखे स्वत्वं बोधयितुं किञ्चित् पदमत्र उपात्तं वर्तते? नास्ति। नास्ति। किन्तु अर्थात् ज्ञायते यत् स्वमुखेनैव स वदति, किन्तु मुखे स्वत्वं बोधयितुं किञ्चित् पदम् अत्र न प्रवृत्तम्। आम्। प्रवृत्तमस्ति? नास्ति। नास्ति। तथापि तत्र भवतां सन्देहः न जायते। राहुलः स्वमुखेन वदति इत्येतत् वाक्यजन्य शाब्दबोधे मुखे विशेषणतया स्वत्वं भासते वा? न भासते। अर्थात् लब्धमपि स्वत्वं मुखे विशेषणतया न भासते। यतोहि मुखे सत्वबोधनाय तादृशं पदं वाक्ये नोपात्तमस्ति। आम् आम्। अवगतम्? आम् महोदय। हाँ। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमामि।